अथ श्रीदत्तसहस्रनामस्तोत्रम् तृतीयः। श्रीगणेशाय नमः। अथ दत्तसहस्रनामस्तोत्रप्रारम्भः। श्रीदत्तात्रेयाय सच्चिदानन्दाय सर्वान्तरात्मने सद्गुरवे परब्रह्मणे नमः। कदाचिच्छङ्कराचार्यश्चिन्तयित्वा दिवाकरम् किं साधितं मया लोके पूजया स्तुतिवन्दनैः। बहुकाले गते तस्य दत्तात्रेयात्मको मुनिः स्वप्ने प्रदर्शयामास सूर्यरूपमनुत्तमम्। उवाच शङ्करं तत्र पतद्रूपमधारयत् प्राप्स्यसे त्वं सर्वसिद्धिकारणम् स्तोत्रमुत्तमम्। उपदेक्ष्ये दत्तनामसहस्रं देवपूजितं दातुं वक्तुमशक्यं च रहस्यं मोक्षदायकम्। जपेषु पुण्यतीर्थेषु चान्द्रायणशतेषु च यज्ञव्रतादिदानेषु सर्वपुण्यफलप्रदम्। शतवारं जपेन्नित्यं कर्मसिद्धिर्न संशयः। एकेनोच्चारमात्रेण तत्स्वरूपं लभेन्नरः। योगत्रयं च लभते सर्वयोगान्न संशयः। मातृपितृगुरूणां च हत्यादोषो विनश्यति। अनेन यः किमित्युक्त्वा रौरवं नरकं व्रजेत् पठितव्यं श्रावितव्यं श्रद्धाभक्तिसमन्वितैः। सङ्करीकृतपापैश्च मलिनीकरणैरपि पापकोटिसहस्रैश्च मुच्यते नात्र संशयः। यद्गृहे संस्थितं स्तोत्रं नाम दत्तसहस्रकं सर्वावश्यादिकर्माणि समुच्चार्य जपेद्ध्रुवम्। तत्तत्कार्यं च लभते मोक्षवान् योगवान् भवेत्। ॐ अस्य श्री दत्तात्रेय सहस्रनाम स्तोत्रमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। श्रीदत्तपुरुषः परमात्मा देवता। ॐ हंस हंसाय विद्महे इति बीजम् सोऽहं सोऽहं च धीमहि इति शक्तिः। हंसः सोऽहं च प्रचोदयात् इति कीलकम्। श्रीपरमपुरुष परमहंस परमात्मप्रीत्यर्थे जपे विनियोगः। अथ न्यासः। ॐ हंसो गणेशाय अंगुष्ठाभ्यां नमः। ॐ हंसी प्रजापतये तर्जनीभ्यां नमः। ॐ हंसूं महाविष्णवे मध्यमाभ्यां नमः। ॐ हंसैः शम्भवे अनामिकाभ्यां नमः। ॐ हंसौ जीवात्मने कनिष्ठिकाभ्यां नमः। ॐ हंसः परमात्मने करतलकरपृष्ठाभ्यां नमः। एवं हृदयादिषडङ्गन्यासः। ॐ हंसः सोऽहं हंसः इति दिग्बन्धः।
अथ ध्यानम् बालार्कप्रभमिन्द्रनीलजटिलम् भस्माङ्गरागोज्ज्वलम् शान्तं नादविलीनचित्तपवनम् शार्दूलचर्माम्बरम् ब्रह्माद्यैः सनकादिभिः परिवृतम् सिद्धैर्महायोगिभिर्दत्तात्रेयमुपास्महे हृदि मुदा ध्येयं सदा योगिनाम्। ॐ श्रीमान् देवो विरूपाक्षो पुराणपुरुषोत्तमः ब्रह्मा परो यतीनाथो दीनबन्धुः कृपानिधिः सारस्वतो मुनिर्मुख्यस्तेजस्वी भक्तवत्सलः धर्मो धर्ममयो धर्मी धर्मदो धर्मभावनः भाग्यदो भोगदो भोगी भाग्यवान् भानुरञ्जनः भास्करो भयहा भर्ता भावभूर्भवतारणः कृष्णो लक्ष्मीपतिर्देवः पारिजातापहारकः सिंहाद्रिनिलयः शम्भुर्व्यङ्कटाचलवासकः कोल्लापुरः श्रीजपवान् माहुरार्जितभिक्षुकः सेतुतीर्थविशुद्धात्मा रामध्यानपरायणः रामार्चितो रामगुरुः रामात्मा रामदैवतः श्रीरामशिष्यो रामज्ञो रामैकाक्षरतत्परः श्रीराममन्त्रविख्यातो राममन्त्राब्धिपारगः रामभक्तो रामसखा रामवान् रामहर्षणः अनुसूयात्मजो देवदत्तश्चात्रेयनामकः सुरूपः सुमतिः प्राज्ञः श्रीदो वैकुण्ठवल्लभः विरजस्थानकः श्रेष्ठः सर्वो नारायणः प्रभुः कर्मज्ञः कर्मनिरतो नृसिंहो वामनोच्युतः कविः काव्यो जगन्नाथो जगन्मूर्तिरनामयः मत्स्यः कूर्मो वराहश्च हरिः कृष्णो महास्मयः रामो रामो रघुपतिर्बुद्धः कल्की जनार्दनः गोविन्दो माधवो विष्णुः श्रीधरो देवनायकः त्रिविक्रमः केशवश्च वासुदेवो महेश्वरः संकर्षणः पद्मनाभो दामोदरपरः शुचिः श्रीशैलवनचारी च भार्गवस्थानकोविदः शेषाचलनिवासी च स्वामी पुष्करिणी प्रियः कुम्भकोणनिवासी च काञ्चीवासी रसेश्वरः रसानुभोक्ता सिद्धेशः सिद्धिमान् सिद्धवत्सलः सिद्धरूपः सिद्धविधि सिद्धाचारप्रवर्तकः रसाहारो विषाहारो गन्धकादि प्रसेवकः
योगी योगपरो राजा धृतिमान् मतिमान् सुखी बुद्धिमान् नीतिमान् बालो युन्मत्तो ज्ञानसागरः योगिस्तुतो योगिचन्द्रो योगिवन्द्यो यतीश्वरः योगादिमान् योगरूपो योगीशो योगिपूजितः काष्ठा योगी दृढप्रज्ञो लम्बिका योगवान् दृढः खेचरश्च खगः पूषा रश्मिवान् भूतभावनः ब्रह्मज्ञः सनकादिभ्यः श्रीपतिः कार्यसिद्धिमान् स्पृष्टास्पृष्टविहीनात्मा योगज्ञो योगमूर्तिमान् मोक्षश्रीर्मोक्षदो मोक्षी मोक्षरूपो विशेषवान् सुखप्रदः सुखः सौख्यः सुखरूपः सुखात्मकः रात्रिरूपो दिवारूपः संध्यात्मा कालरूपकः कालः कालविवर्णश्च बालः प्रभुरतुल्यकः सहस्रशीर्षा पुरुषो वेदात्मा वेदपारगः सहस्रचरणोऽनन्तः सहस्राक्षो जितेन्द्रियः स्थूलसूक्ष्मो निराकारो निर्मोहो भक्तमोहवान् महीयान् परमाणुश्च जितक्रोधो भयापहः योगानन्दप्रदाता च योगो योगविशारदः नित्यो नित्यात्मवान् योगी नित्यपूर्णो निरामयः दत्तात्रेयो देयदत्तो योगी परमभास्करः अवधूतः सर्वनाथः सत्कर्ता पुरुषोत्तमः ज्ञानी लोकविभुः कान्तः शीतोष्णसमबुद्धकः विद्वेषी जनसंहर्ता धर्मबुद्धिविचक्षणः नित्यतृप्तो विशोकश्च द्विभुजः कामरूपकः कल्याणोऽभिजनो धीरो विशिष्टः सुविचक्षणः श्रीमद्भागवतार्थज्ञो रामायण विशेषवान् अष्टादशपुराणज्ञो षड्दर्शन विजृम्भकः निर्विकल्पः सुरश्रेष्ठो ह्युत्तमो लोकपूजितः गुणातीतः पूर्णगुणो ब्रह्मण्यो द्विजसंवृतः दिगंबरो महाज्ञेयो विश्वात्मात्मपरायणः वेदान्तश्रवणो वेदी कलावान् निष्कलत्रवान् मितभाष्यमितभाषी च सौम्यो रामो जयः शिवः सर्वजित् सर्वतो भद्रो जयकांक्षी सुखावहः प्रत्यर्थिकीर्तिसंहर्ता मन्दरार्चितपादुकः वैकुण्ठवासी देवेशो विरजाश्नातमानसः श्रीमेरुनिलयो योगी
बालार्कसमकान्तिमान् रक्ताङ्गः श्यामलाङ्गश्च बहुवेषो बहुप्रियः महालक्ष्म्यन्नपूर्णेशः स्वधाकारो यतीश्वरः स्वर्णरूपः स्वर्णदायी मूलिकायन्त्रकोविदः आनीतमूलिकायन्त्रो भक्ताभीष्टप्रदो महान् शान्ताकारो महामायो माहुरस्थो जगन्मयः बद्धाशनश्च सूक्ष्मांशी मिताहारो निरुद्यमः ध्यानात्मा ध्यानयोगात्मा ध्यानस्थो ध्यानसत्प्रियः सत्यध्यानः सत्यमयः सत्यरूपो निजाकृतिः त्रिलोकगुरुरेकात्मा भस्मोद्धूलितविग्रहः प्रिया प्रियसमः पूर्णो लाभालाभसमप्रियः सुखदुःखसमो ह्रीमान् हिताहितसमः परः गुरुर्ब्रह्मा च विष्णुश्च महाविष्णुः सनातनः सदाशिवो महेन्द्रश्च गोविन्दो मधुसूदनः कर्ता कारयिता रुद्रः सर्वचारी तु याचकः सम्पत्प्रदो वृष्टिरूपो मेघरूपस्तपः प्रियः तपोमूर्तिस्तपोराशिस्तपस्वी च तपोधनः तपोमयस्तपः शुद्धो जनको विश्वशृग्विधिः तपः सिद्धस्तपस्साध्यस्तपः कर्ता तपः क्रतुः तपः शमस्तपः कीर्तिस्तपोदारस्तपोत्ययः तपोरेतस्तपो ज्योतिस्तपात्मा चात्रिनन्दनः निष्कल्मषो निष्कपटो निर्विघ्नो धर्मभीरुकः वैद्युतस्तारककर्म वैदिको ब्राह्मणो यतिः नक्षत्रतेजादीप्तात्मा परिशुद्धो विमत्सरः जटे कृष्णाजिनपदो व्याघ्रचर्मधरो वशे जितेन्द्रियश्चीरवासाः शुक्लवस्त्राम्बरो हरिः चन्द्रानुजश्चन्द्रमुखः शुकयोगी वरप्रदः दिव्ययोगी पञ्चतपो मासर्तु वत्सराननः भूतज्ञो वर्तमानज्ञ भाविज्ञो धर्मवत्सलः प्रजाहितः सर्वहितः अनिन्द्यो लोकवन्दितः आकुञ्चयोगसम्बद्ध मलमूत्ररसादिकः कनकीभूतमलवान् राजयोगविचक्षणः शकटादिविशेषज्ञो लम्बिकानीतितत्परः प्रपञ्चरूपी बलवान् एककौपीनवस्त्रकः दिगम्बरः सोत्तरीयः सजटः सकमण्डलुः निर्दण्डश्चासिदण्डश्च स्त्रीवेषः पुरुषाकृतिः तुलसी काष्ठमाली च रौद्रः स्फटिकमालिकः निर्मालिकः
शुद्धतरः स्वेच्छा अमरवान् परः ऊर्ध्वपुण्डस्त्रिपुण्ड्राङ्को द्वन्द्वहीनः सुनिर्मलः निर्जटः सुजटो हेयो भस्मशायी सुभोगवान् मूत्रस्पर्शो मलस्पर्शो जातिहीनः सुजातिकः अभक्ष्याभक्षो निर्भक्षो जगद्वन्दितदेहवान् भूषणो दूषणसमः कालाकालो दयानिधिः बालप्रियो बालरुचिर्बालवानतिबालकः बालक्रीडो बालरतो बालसङ्घवृतो बली बाललीला विनोदश्च कर्णाकर्षणकारकः क्रयानीतवणिक्पण्यो गुडसूपादिभक्षकः बालवद्गीतहृष्टश्च मुष्टियुद्धकरश्चलः अदृश्यो दृश्यमानश्च द्वन्द्वयुद्धप्रवर्तकः पलायमानो बालाढ्यो बालहासः सुसङ्गतः प्रत्यागतः पुनर्गच्छच्चक्रवद्गमनाकुलः चोरवद्धृतसर्वस्वो जनतार्तिकदेहवान् प्रहसन् प्रवदन् दत्तो दिव्यमङ्गलविग्रह मायाबालश्च मायावी पूर्णलीलो मुनीश्वरः माहुरेशो विशुद्धात्मा यशस्वी कीर्तिमान् युवा सविकल्पः सच्चिदाभो गुणवान् सौम्यभावनः पिनाकी शशिमौली च वासुदेवो दिवस्पतिः सुशिराः सूर्यतेजश्च श्रीगम्भीरोष्ठ उन्नतिः दशपद्मा त्रिशीर्षश्च त्रिभिर्व्याप्तो द्विशुक्लवान् त्रिसमश्च त्रितात्मश्च त्रिलोकश्च त्रयम्बकः चतुर्द्वन्द्वस्त्रियवनस्त्रिकामो हंसवाहनः चतुष्कलश्चतुर्दंष्ट्रो गतिः शम्भुः प्रियाननः चतुर्मतिर्महादंष्ट्रो वेदांगी चतुराननः पंचशुद्धो महायोगी महाद्वादशवानकः चतुर्मुखो नरतनु रजेयश्चाष्टवंशवान् चतुर्दश समद्वन्द्वो मुकुराङ्को दशांशवान् वृषाङ्को वृषभारूढश्चन्द्रतेजाः सुदर्शनः सामप्रियो महेशानश्चिदाकारो नरोत्तमः दयावान् करुणापूर्णो महेन्द्रो माहुरेश्वरः वीरासनसमासीनो रामो रामपरायणः इन्द्रो बह्निर्यमः कालो निर्ऋतिर्वरुणो यमः वायुश्च रुद्रश्चैशानो लोकपालो महायशाः यक्षगन्धर्वनागश्च किन्नरः शुद्धरूपकः विद्याधरश्चाहिपतिश्चारणः
पन्नगेश्वरः चण्डिकेशः प्रचण्डश्च घण्टानादरतः प्रियः वीणाध्वनिर्वैनतेयो नारदस्तुम्बुरुर्हरः वीणा प्रचण्डसौन्दर्यो राजीवाक्षश्च मन्मथः चन्द्रो दिवाकरो गोपः केसरी सोमसोदरः सनकः शुकयोगी च नन्दी षण्मुखरागकः गणेशो विघ्नराजश्च चन्द्राभो विजयो जयः अतीतकालचक्रश्च तामसः कालदण्डवान् विष्णुचक्रः त्रिशूलेन्द्रो ब्रह्मदण्डो विरुद्धकः ब्रह्मास्त्ररूपः सत्येन्द्रः कीर्तिमान् गोपतिर्भवः वसिष्ठो वामदेवश्च जावाली कण्वरूपकः संवर्तरूपो मौद्गल्यो मार्कण्डेयश्च कश्यपः त्रिजटो गार्ग्यरूपी च विशनाथो महोदयः त्वष्टा निशाकरः कर्म काश्यपश्च त्रिरूपवान् जमदग्निः सर्वरूपः सर्वनादो यतीश्वरः अश्वरूपी वैद्यपतिर्गरकण्ठोऽम्बिकार्चितः चिन्तामणिः कल्पवृक्षो रत्नाद्रिरुदधिप्रियः महामण्डूकरूपी च कालाग्निसमविग्रहः आधारशक्तिरूपी च कूर्मः पञ्चाग्निरूपकः क्षीरार्णवो महारूपी वराहश्च धृतावनिः ऐरावतो जनः पद्मो वामनः कुमुदात्मवान् पुण्डरीकः पुष्पदन्तो मेघश्छन्नो भ्रचारकः सितोत्पलाभो द्युतिमान् दृढोरस्कः सुरार्चितः पद्मनाभः सुनाभश्च दशशीर्षः शतोदरः अवाङ्मुखो पञ्चवक्त्रो रक्षाख्यात्मा द्विरूपकः स्वर्णमण्डलसञ्चारी वेदिस्थः सर्वपूजितः स्वप्रसन्नः प्रसन्नात्मा स्वभक्ताभिमुखो मृदुः आवाहितः सन्निहितो वरदो ज्ञानिवत्स्थितः शालिग्रामात्मको ध्यातो रत्नसिंहासनस्थितः अर्घ्यप्रियः पाद्यतुष्टश्चाचम्यार्चितपादुकः पञ्चामृतः स्नानविधि शुद्धोदक सुसञ्चितः गन्धाक्षतसुसम्प्रीतः पुष्पालङ्कारभूषणः अङ्गपूजाप्रियः सर्वो महाकीर्तिर्महाभुजः नामपूजाविशेषज्ञः सर्वनामस्वरूपकः धूपितो दिव्यधूपात्मा दीपितो बहुदीपवान् बहुनैवेद्यसंहृष्टो नीराजनविराजितः
सर्बातिरञ्जितानन्दः सौख्यवान् धवलार्जुनः। विरागो निर्विरागश्च यज्ञार्चाङ्गो विभूतिकः उन्मत्तो भ्रान्तचित्तश्च शुभचित्तः शुभाहुतिः। सुरैरिष्टो लघिष्ठश्च बह्निष्ठो बहुदायकः महिष्ठः सुमहौजाश्च बलिष्ठः सुप्रतिष्ठितः। काशीगङ्गाम्बुमज्जश्च कुलश्रीमन्त्रजापकः चुकुरान्वितभालश्च सर्वाङ्गालिप्तभूतिकः। अनादिनिधनो ज्योतिर्भार्गवाद्यः सनातनः तापत्रयोपशमनो मानवासो महोदयः। ज्येष्ठः श्रेष्ठो महारौद्रः कालमूर्तिः सुनिश्चयः ऊर्ध्वः समूर्ध्वलिङ्गश्च हिरण्यो हेमलिङ्गवान्। सुवर्णः स्वर्णलिङ्गश्च दिव्यसूतिर्दिवस्पतिः दिव्यलिङ्गो भवो भव्यः सर्वलिङ्गस्तु सर्वकः। शिवलिङ्गः शिवो मायो ज्वलस्तु ज्वललिङ्गवान् आत्मा चैवात्मलिङ्गश्च परमो लिङ्गपारगः। सोमः सूर्यः सर्वलिङ्गः पाणियन्त्रपवित्रवान् सद्यो जातो तपोरूपो भवोद्भव अनीश्वरः। तत्सविदुरूपसविता वरेण्यश्च प्रचोदयात् दूरदृष्टिर्दूरगतो दूरश्रवणतर्पितः। योगपीठस्थितो विद्वान् नमस्कारितरासभः नमस्कृतशुनश्चापि वज्रकष्ट्यातिभीषणः। ज्वलन्मुखः प्रतिवीणा सखङ्गो द्रावितप्रजः पशुघ्नश्च रसोन्मत्तो रसोर्ध्वमुखरञ्जितः। रसप्रियो रसात्मा च रसरूपी रसेश्वरः रसाधिदैवतो भौमो रसाङ्गो रसभावनः। रसोन्मयो रसकरो रसेन्द्रो रसपूजकः रससिद्धः सिद्धरसो रसद्रव्यो रसोन्मुखः। रसाङ्कितो रसापूर्णो रसदो रसिको रसे गन्धकादस्तालकादो गौरः स्फटिकसेवनः। कार्यसिद्धः कार्यरुचिर्बहुकार्यो न कार्यवान् अभेदी जनकर्ता च शङ्खचक्रगदाधरः। कृष्णाजिनकिरीटी च श्रीकृष्णाजिनकञ्चुकः मृगयायी मृगेन्द्रश्च गजरूपी गजेश्वरः। दृढव्रतः सत्यवादी कृतज्ञो बलवान् बलः गुणवान् कार्यवान् दान्तः कृतशोभो दुरासदः। सुकालो भूतनिहितः
समर्थश्चाण्डनायकः सम्पूर्णदृष्टिरक्षुब्धो जनैकप्रियदर्शनः नियतात्मा पद्मधरो ब्रह्मवांश्चानसूयकः उञ्छवृत्तिरनीशश्च राजभोगी सुमालिकः सुकुमारो जराहीनो चोरघ्नो मञ्जुलक्षणः सुपदः स्वङ्गुलीकश्च सुजङ्घः शुभजानुकः शुभोरुः शुभलिङ्गश्च सुनाभो जघनोत्तमः सुपार्श्वः सुस्तनो नीलः सुवक्षश्च सुजत्रुकः नीलग्रीवो महास्कन्धः सुभुजो दिव्यजङ्घकः सुहस्तरेखो लक्ष्मीवान् दीर्घपृष्ठो यतिश्चलः बिम्बोष्ठः शुभदन्तश्च विद्युज्जिह्वः सुतालुकः दीर्घनासः सुताम्राक्षः सुकपोलः सुकर्णकः निमीलितोन्मीलितश्च विशालाक्षश्च शुभ्रकः शुभमध्यः सुभालश्च सुशिरान्नीलरोमकः विशिष्टग्रामणिस्कन्धः शिखिवर्णो विभावसुः कैलासेशो विचित्रज्ञो वैकुण्ठेन्द्रो विचित्रवान् मनसेन्द्रश्चक्रवालो महेन्द्रो मन्दराधिपः मलयो विन्ध्यरूपश्च हिमवान् मेरुरूपकः सुवेशो नव्यरूपात्मा मैनाको गन्धमादनः सिंहलश्चैव वेदाद्रिः श्रीशैलः क्रकचात्मकः नानाचलश्चित्रकूटो दुर्वासाः पर्वतात्मजः यमुना कृष्णवेणीशो भद्रेशो गौतमीपतिः गोदावरीशो गंगात्मा शोणकः कौशिकीपतिः नर्मदेशस्तु कावेरी ताम्रपर्णीश्वरो जटी सरिद्रूपा नदात्मा च समुद्रः सरिदीश्वरः ह्रादिनीशः पावनीशो नलिनीशः सुचक्षुमान् सीतानदीपतिः सिन्धूरेवेशो मुरलीपतिः लवणेक्षुः क्षीरनिधिः सुराब्धिः सर्पिरम्बुधिः दयाब्धि शुद्धजलधिस्तत्त्वरूपो धनाधिपः भूपालमधुरागज्ञो मालतीरागकोविदः पौण्ड्रक्रियाज्ञः श्रीरागो नानारागार्णवान्तकः वेदादिरूपो ह्रीरूपो क्लम्रूपः क्लीम्बिकारकः ब्रुह्मयः क्लीम्मयः प्रख्यो हुम्मयः क्रौम्मयो भटः ध्रीमयो लुङ्मयो गाङ्गो घम्मयो खम्मयो खगः खम्मयो ज्ञम्मयश्चाङ्गो
बीजांगो बीजजम्मयः झंकरष्टंकरष्टंको डंकरी ठंकरोणुकः तंकरस्थंकरस्तुंगो द्रामुद्रारूपकः सुदः दक्षो दंडी दानवघ्नो अप्रतिद्वन्द्वबामदः धम्रूपो नं स्वरूपश्च पंकजाक्षश्च फम्मयः महेन्द्रो मधुभोक्ता च मंदरेतास्तु भम्मयः रम्मयो रिंकरो रंगो लंकरः वम्मयः शरः शंकरः षण्मुखो हंसः शंकरः शंकरोक्षयः ओमित्येकाक्षरात्मा च सर्वबीजस्वरूपकः श्रीकरः श्रीपदः श्रीशः श्रीनिधिः श्रीनिकेतनः पुरुषोत्तमः सुखी योगी दत्तात्रेयो हृदि प्रियः तत्संयुतः सदा योगी धीरतन्त्रसुसाधकः पुरुषोत्तमो यतिश्रेष्ठो दत्तात्रेयः सखीत्ववान् वसिष्ठवामदेवाभ्यां दत्तः पुरुष ईरितः यावत्तिष्ठते यस्मिन् तावत्तिष्ठति तत्सुखी य इदं शृणुयान्नित्यं ब्रह्म सायुज्यतां व्रजेत् भुक्तिमुक्तिकरं तस्य नात्र कार्या विचारणा आयुष्मत्पुत्रपौत्रांश्च दत्तात्रेयः प्रदर्शयेत् धन्यं यशस्यमायुष्यं पुत्रभाग्यविवर्धनं करोति लेखनादेव परार्थं वा न संशयः यः करोत्युपदेशं च नाम दत्तसहस्रकं स च याति च सायुज्यं श्रीमान् श्रीमान्न संशयः पठनाच्छ्रवणाद् वापि सर्वान् कामान् वाप्नुयात् खेचरत्वं कार्यसिद्धिं योगसिद्धिमवाप्नुयात् ब्रह्मराक्षसवेतालैः पिशाचैः कामिनीमुखैः पीडाकरैः सुखकरैर्ग्रहैर्दुष्टैर्न बाध्यते देवैः पिशाचैर्मुच्येत सकृदुच्चारणेन तु यस्मिन् देशे स्थितं चैतत्पुस्तकं दत्तनामकं पञ्चयोजनविस्तारं रक्षणं नात्र संशयः सर्वबीजसमायुक्तं स्तोत्रं नाम सहस्रकम् सर्वमन्त्रस्वरूपं च दत्तात्रेयस्वरूपकम् एकवारं पठित्वा तु ताम्रपात्रे जलं स्पृशेत् पीत्वा चेत् सर्वरोगैश्च मुच्यते नात्र संशयः स्त्रीवश्यं पुरुषवश्यं राजवश्यं जयावहम् सम्पत्प्रदं मोक्षकरं पठेन्नित्यमतन्द्रितः लीयतेऽस्मिन् प्रपञ्चार्थान् वैरिशोकादिकारितः पठनात्तु प्रसन्नोऽहं शङ्कराचार्यबुद्धिमान् भविष्यसि
न सन्देहः पठितः प्रातरेव माम् उपदेक्ष्ये सर्वयोगान् लम्बिकादिबहून् वरान् दत्तात्रेयस्तु चेत्युक्त्वा स्वप्ने चान्तरधीयत स्वप्नादुत्थाय चाचार्यः शङ्करो विस्मयं गतः स्वप्नोपदेशितं स्तोत्रं दत्तात्रेयेण योगिना सहस्रनामकं दिव्यं पठित्वा योगवान् भवेत् ज्ञानयोगयतित्वं च परकाया प्रवेशनम् बहुविद्याखेचरत्वं दीर्घायुस्तत्प्रसादतः तदारभ्य भुवि श्रेष्ठः प्रसिद्धश्चाभवद्यति। इति श्रीशङ्कराचार्य स्वप्नावस्थायां दत्तात्रेयोपदेशितं सकलपुराणवेदोक्त प्रपञ्चार्थसारवत् स्तोत्रं सम्पूर्णम्। श्रीगुरुभ्यो नमः। हरिः ओम्।